क्षयस्य हि क्षयस्य देव क्षयस्य देव भूरेर्भूरेर्देव क्षयस्य देव भूरे श्याम वामभाजो धिया वामभाजस्याम श्याम वामभाजो वामभाजस्याम वामभाज इति वामभाजः श्यामेति श्याम विष्णोर्विष्णोर्नुकम् वीर्याणि नुकम् विष्णोर्नुकम् वीर्याणि नुकम् वीर्याणि प्रप्रवीर्याणि नुकम् वीर्याणि वीर्याणि प्रवोचम् प्रवीर्याणि वीर्याणि प्रवोचम् प्रप्रवोचय्यो यो वोचम् प्रप्रवोचय्यः यो वोचय्यः पार्थिवानि यो वोचय्यः पार्थिवानि यो यः पार्थिवानि विभमे पार्थिवानि यो यः पार्थिवानि विभमे पार्थिवानि विममे रजागुंसि विममे पार्थिवानि विममे रजागुंसि विममे रजागुंसि यो रजागुंसि विममे रजागुंसि यः मम इति विममे रजागुंसि यो रजागुंसि यो अस्कभायदस्कभायद्यो रजागुंसि यो अस्कभायदस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थगो सधस्थम् सधस्थमुत्तरमुत्तरमुत्तरगुं सधस्थम् विचक्रमाणः सधस्थमुत्तरमुत्तरगुं सधस्थम् विचक्रमाणः सधस्थम् विचक्रमाणः सधस्थगुं सधस्थम् विचक्रमाणस्त्रेधा विचक्रमाणः सधस्थगुं सधस्थम् विचक्रमाणस्त्रेधा सधस्थमिति सधस्थम् विचक्रमाणस्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगाय स्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगायः विचक्रमाण इति विचक्रमाणः त्रेधोरुगाय उरुगायस्त्रेधा त्रेधोरुगायो विष्णोरुगाय स्त्रेधा त्रेधोरुगायो विष्णोः विष्णोरुगाय उरुगायो विष्णोरराटम् उरुगायो विष्णोरराटम् उरुगाय इत्युरुगायः विष्णोरराटमस्य शिरराटम् विष्णोरराटमस्य शिरराटगुं रराटमसि विष्णोर्विष्णोरसि